अथवारिणि घोरतरं पणिनं प्रतिवारयुतं कृतधीर्भगवन् धृतमारिदतीरगणीपतुरं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा ठदवारिणि दूरतरं न्यपतः परिगूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्बि विजृम्भजला परिमज्जयति स्म धनुःसतकं तटिनी झटिति स्फुटघोषवती अददिक्षु विदिक्षु परीक्षुभितभ्रमितो दरवारि निनादभरैः उदकादुरगाधिपति स्वधुपान्तमसाशान्त रुषान्धमनाः पणशृङ्गसहस्रविनिसृ नमरज्वलदग्निकणोग्रविशाम्बुधरं पुरतः पणिनं समलोकयधा बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षि परीक्षरदृग्रविशस्वनुष्मभर समहाबभुजगः परिदस्य भवन्तमनन्तबलम् अमवेष्ट यदस्फुटचेष्टमहो विलोक्य भवन्तमधाकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष गताय मुनां पशुपाः अखिलेषु विभो भवदीयधम् अमवलोक्य जिहासुषु जीवभरं फणिबन्धुना मासु विमुच्य जवाद् उदगम्यतः सजुषा भवता अधिरुह्य ततः फणिराजपणान्नृते भवता मृदुपादरुचा कलिसिञ्जितनूपुरमञ्जु मिलत्करकङ्कणसङ्कुलसङ्कण्वितं जहृषुः पशुपास्तु तुषुर्मनयो ववृषुः कुसुमानि शुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगदात्। समाप्तम्।